अथ तन्त्रोक्तं रात्रिसूक्तम्। ॐ नमश्चण्डिकायै। ॐ विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः स्वाहा। ब्रह्मोवाच। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता स्वाहा। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा स्वाहा। त्वयेतद्धार्यते विश्वं त्वयेतत्सृज्यते जगत् त्वयेतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा स्वाहा। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये स्वाहा। महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी स्वाहा। प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा स्वाहा। त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिस्तदा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च स्वाहा। खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्किनी चापिनी बाणा भुषुण्डी परिघायुधा स्वाहा। सौम्या सौम्यतरा शेषा सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी स्वाहा। यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा स्वाहा। यया त्वया जगत्स्रष्टा जगत्पात्यत्तियो जगत् सोऽपि निद्रावशं नीतिः कस्त्वां स्तोतुमिहेश्वरः स्वाहा। विष्णुशरीरग्रहणमहमीशान एव च कारितास्ते यतोत्तस्त्वां कस्तोतुं शक्तिमान् भवेत् स्वाहा। सा त्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयेतौ दुराधर्षा वसुरौ मधुकैटभौ स्वाहा। प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्या हन्तु मेतौ महासुरौ स्वाहा। इति तन्त्रोक्तं रात्रिसूक्तम्।